लक्ष्मीः उभयतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुदमे गृहात् गन्धद्वारा दुराधर्षां नित्यपृष्ठां करीषिणीं ईश्वरी सर्वभूतानां तामिहोप्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमश्रीमही पशूनारूपमन्यस्य मयि श्रीशयतायशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम् श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि शिक्ली तव समे गृहे निचदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करीं पुष्टिम् पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मी जातवेदोम आवह आद्रां यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मी जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहं यश्रुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चञ्च च श्रीकामः सततं जपे श्री सूक्त आवर्तन दुसरे हिरण्यवर्णा हरिणी लक्ष्मी आवह जातवे जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वावृतमध्या अस्ति नादप्रबोधिनी श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कां सोस्मितां हिरण्यप्राकारा आद्रां ज्वलन्तीं तृप्तान् तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपवये श्रियं चन्द्राम् प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमी शरणं प्रपदे अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भार्या अलक्ष्मी उपै तु देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामलां ज्येष्ठाम् अलक्ष्मिर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्णुत मे गृहात् गन्धद्वारां दुरादर्शाम् नित्यपृष्ठां करीषिणीम् ईश्वरी सर्वभूतानां कामिहोपव्यये श्रियं मनसः काममाकूतिं वाचः सत्यं श्रीमही पशूनारूपमन्यस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तुसिग्धानी चिकली तव स मे गृहे निचदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करीं पुष्टी पिङ्गलां पद्ममालिनी चन्द्रा लक्ष्मी जातवेदोम आवह आ व्यष्टी सुवर्णां हेममालिनी सूर्या हिरण्मयी लक्ष्मी जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभुतम गावो दास्योऽश्वान् विन्देयं पुरुषानहं यशुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रीसूक्त आवर्तन तिस्रे ओ हिरण्यवर्णा सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मी आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाव्रतमध्या अस्ति नादप्रभोदिनीं श्रियं देवीमुपवये श्रीर्मादेवीशतां तां सोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णा मिहोपव्यये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्ठामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भार्या अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासां ज्येष्ठाम् अलक्ष्मीर्णाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीव सर्वभूतानां तामिहोप्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमही पशूनारूपमन्यस्य मयि श्रीशयताव्यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिकली तव स मे निचदेवी मातरं श्रियम् सय मे कुले आद्रां पुष्करिणीं पुष्टी पिङ्गलां पद्ममालिनी चन्द्रां हिरणमयीं लक्ष्मी जातवेदोम आवह आद्रां व्यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदोम आवह, ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्याम हिरण्यं प्रभुदं गावो श्वान, विन्देयं पुरुषानहं प्रयतो भूत्वा जुहुयादाजमन्वहम् सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ हिरण्यवर्णावर्णीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयी लक्ष्मी आवह। ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाध्या हस्तिनादप्रभोरिणि श्रियं देवीमुपवये श्रीर्वा देवी, देवी जुषताम् ं सोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपव्य श्रियम्